बोल भवानी माता की जगदंब माता की చక్కగా పూజా కార్యక్రమం జరుగుతోంది. పూజ అయిన అనంతరం మళ్ళీ మనకు సంగీత విభావరి ప్రారంభం కాబోతోంది. అని చేస్తున్న భక్తులందరూ కూడా స్వాగతం పలుకుతూ భవానీ మాత పూజ అనంతరం మళ్ళీ మన ప్రోగ్రాం ప్రారంభించుకుందాం. థ్యాంక్ యూ. బోల్ భవానీ మాతాకి. चंद्रग्रह देवतानावाहयामि स्थापयामि पूजयामि ओम अग्निर्मूढादिवाहगुत्पते प्रदुध्यायमपाघं रेतागं सजन्मतीं अंगारकग्रह देवतानावाहयामि स्थापयामि पूजयामि ओम अद्भुतस्माग्नेवद्यार्केण मिष्टापूर्तेशदे दामञ्चां पुनः विवाहमनुतागं सीत्वैदन्तमेदं बुधग्रह देवतानावाहयामि स्थापयामि पूजयामि ओम आत्म्यमध्यपादिगुणेषु यद्धेदैश्च सत्ता प्रजात तस्मातो द्रविणं देहि चित्रम् बृहस्पति ग्रह देवतानावाहयामि स्थापयामि पूजयामि अंशनामकादि पूजा हिनिरात्रस्वरूं शुक्र ग्रह देवतानावाहयामि स्थापयामि पूजयामि ओम शमग्निरग्निविस्करच्छन्नस्ताप सूर्यः शं भादवाद्रवावसः शनैश्चर ग्रह देवतानावाहयामि स्थापयामि पूजयामि ओम ध्यानचित्रा आभूदूति सदा वस्तका आकिधस्याहुतां राहु ग्रह देवतानावाहयामि स्थापयामि पूजयामि ओम ध्यानचित्रा आभूदूति सदा वस्तका आकिधस्याहुतां राहु ग्रह देवतानावाहयामि स्थापयामि पूजयामि ओम केदं नन्नगीत वेपेशो मर्यावेशेन सिं सिद्धिरजायताहं पूजयामि साक्षात् श्री महाज्ञान गौरी ब्रह्माण्डनाय सस्याराध्य श्री देवी भूदेवी समस्त श्री महा वेंकटेश्वर ईश्वरीं सर्वभूतानां गन्धान्धायामि गन्धाभ्यनिष्टकार्याभिजर्तन हरिद्राचन्द्रकुङ्कुमलेपनानि समर्पयामि अक्षतानां समर्पयामि पुष्पै पूजयामि पुष्पमालां समर्पयामि हरिद्राचन्द्रकुङ्कुमलेपनानि समर्पयामि अक्षतानां समर्पयामि अक्षतानाभ्यं संकल्पयुक्तानाभ्याम् इष्टकार्याभिजर्तन संकल्पयुक्तानाभ्याम् पुष्पादीं पूजयामि पुष्पमालां समर्पयामि साक्षात् श्री महालक्ष्मी देवतानां आवाहयामि स्थापयामि पूजयामि साक्षात् श्री महादेवतानां इष्टकार्याभिजर्तन अष्टलक्ष्मी देवतान् आवाहयामि स्थापयामि पूजयामि आवाहनाभ्य अक्षतानां समर्पयामि अक्षतानाभ्यां पुष्पादीं पूजयामि पुष्पमालां समर्पयामि साक्षात् श्री महादेवतानां इष्टकार्याभिवृद्धिद्वारानाभ्यां मम संकल्पयुक्तानां साक्षात् श्री महादेवतानां ओम साक्षात् अष्टलक्ष्मी देवतानाभ्य धनलक्ष्मी नावाहयामि स्थापयामि पूजयामि आवाहनादि अक्षतानां समर्पयामि धनस्योपानाभ्यंशकार्याभिद्धानानां साक्षात् श्री महादेवतानां संकल्पयुक्तानाभ्याम् अष्टैश्वर्याभिवृद्ध्यर्थं संकल्पयुक्तानां साक्षात् श्री महादेवतानां अनुग्रहसिद्धिरस्तु ఆవాహయామి స్థాపయామి పూజయామి. అమ్మవారికి ఎదురుగా ఎవరు నిలబడకూడదమ్మా, ప్రశాంతంగా కూర్చోవచ్చు. అమ్మవారు రావాలంటే అడ్డముంటే ఎట్లా వస్తుందమ్మా మనకు? పిల్లలందరూ బయట ఆడుకోబెట్టాలి. అందరూ ఆనందంగా కూర్చొని కుంకుమార్చన చేసుకున్న తర్వాతనే తీర్థస్నానం చేసుకున్న తర్వాతనే చేసుకున్నాం. 15 నిమిషాలలో పూజ పూర్తవుతుంది. కుంకుమార్చన దేవతానాధిష్టకార్య అష్ట లక్ష్మీ అనుగ్రహరాశిద్ధత్తేన గంధాన్ ధారయామి. हरिद्राचंदन कुंकुम विलेपनाभ्येन अक्षतानां समर्पयामि पुष्पै पूजयामि मातानुग्रहकरासिद्ध्यर्थेन अक्षतानां समर्पयामि.
साक्षात् श्री महालक्ष्मी महाकाली सरस्वती देवता दिनस्तैश्वर्यार्थं आसनं समर्पयामि सुवर्णाकस्य लोके देवदुष्टान्मुदारां तां पद्मिनीं मे शरणम् अहं प्रपद्ये अलक्ष्मीर्मेण स्थितां तां वृणे తమ్ముడు కొద్దిగా వెనకరా తమ్ముడు ప్లీజ్ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चान्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहां तां महावह जातवेदलक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्ध्ये निन्यामुष्टं पुरुषानहम् अस्य पूर्वरदवध्यां हस्तिर्नाथप्रबोधिनीं श्रियं देही उपपक्याये श्रीर्मादेवी दिशतां कांसोऽस्मितां हिरण्यप्राकारामार्धां जयन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्याये श्रियं चान्द्रां प्रभासामि स्वागतन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणम् अहं प्रपद्ये लक्ष्मीं येन स्थितां तां वृणीम् आदित्यावर्णितपसोदिजातोः दद्वारद्वादश्यं नित्यपुष्टां करेशिनी तां पद्मिनीं मे शरणम् अहं प्रपद्ये लक्ष्मीर्मेण स्थितां तां वृणे आदित्यावर्णितपसोदिजातोः वनस्पतिस्तोक्षोधा बिल्वहां तस्या बलायतवसानुदन्तोः मायां तारायश्च ब्राह्म्या लक्ष्मीः उभयेतु मां देवशकं कीर्तिश्चां मन्नासहां राधभ्यूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमध्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयमहम् असमध्यं च सर्वारविन्दुदमे गृहात्तुं नन्दध्वारद्वादश्यं नित्यपुष्टां करीशिनीः ईश्वरीं सर्वभूतानां तां क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयमहम् असमध्यं च सर्वारविन्दुदमे गृहात्तुं नन्दध्वारद्वादश्यं नित्यपुष्टां करीशिनीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम् श्रीर्मे भजतो लक्ष्मीर्मे नश्यतो मनस्सः काममाकुलीं भासश्चमसीमहीं पशुनागं रूपमन्यस्यामयश्री श्रेतां विशहां कर्धमेन प्रजाभूतमे सम्भवत्कर्दमां श्रियं वासयमेतोः वनस्पतिस्तौक्षोधामिवः तस्यापनारितपसानुदन्तोः मायां तारायश्च ब्राह्म्या लक्ष्मीः उभयेतु मां देवशकं कीर्तिश्चां मन्नासहां राधभ्योतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमध्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयामहम् असमध्यं च मेनस्यतो मनस्सः काममाकुतीं वाचश्चमसीमहि पशुनागं रूपमन्यश्चामयश्रीं श्रेतां विशहां कर्धमेन प्रजाभूतमे सम्भवकर्धमां श्रियं वासयमे कुले मातरं पद्ममालिनीम् हरितप्रासितां प्रेमेदां सुवर्जितां मत्यन्त आनुकूलिकाफलसिद्ध्यर्थेन कनकदुर्गा अन्तर्गतस्यानादिनसी महालक्ष्मीं तिलकां धारयामि तिलकार्थेन अक्षितानां समर्पयामि साक्षात् श्री महालक्ष्मी देवतानाथेन अक्षितानां समर्पयामि అందరూ నిశ్శబ్దంగా ఉండాలి. బోలో శ్రీ మహాలక్ష్మి మాతాకి సౌలక్ష్మి. అంతమంది అమ్మవార్లు ఉన్నా కానీ మహాలక్ష్మి కావద్దు అనేవారు లేరు. అందుకోసమని తప్పనిసరిగా మహాలక్ష్మి జై అంటే మన బోయినపల్లి మొత్తం వినపడేటట్టుగా జై అని వినిపించాలి. మళ్ళొకసారి బోలో శ్రీ మహాలక్ష్మి మాతాకి. శ్రీ మహాలక్ష్మి దేవతానాథేన సాక్షాత్ శ్రీ మహాదేవతానాథేన ఇష్టకార్య ప్రసిద్ధి ద్వారానాథేన ఒక్కొక్క పువ్వు ఒక్కొక్క 1 రూపీ కాయిన్ పెడుతూ ओम श्रीमात्रे नमः श्री शक्ति नमः महादेवी नमः महाशक्ति नमः निरापति नमः अशेष निरंजन नमः महादेवी नमः महाशक्ति नमः
महातृप्ते नमः महाकृत्ये नमः आधारशक्ते नमः अनन्तशक्ते नमः महादेव्ये नमः इष्टशक्ते नमः वरलक्ष्मी नमः ओम श्री महाराज्ञे नमः श्रीमत्सी हंसेश्वराय नमः श्रीमन्नारायण प्रेताय नमः ओम सिद्धाय नमः श्रीमत्ये नमः श्रीमदे प्रियाय नमः श्रीसागर संभूये नमः ओम चोरण समद्भुताय नमः हंसा प्रभोदिन्ये नमः ओम साम्राज्यजान्ये नमः देव्ये नमः गोपिन्ये नमः ओम धनलक्ष्मी नमः महोदराय नमः ओम प्रबोधस्ते रत्नान्ये नमः गायत्महारूपाय नमः गायलक्ष्मी महाविदाय नमः ओम पशुसंपत्स्वरूपाय नमः ओम भेद विद्युत बुद्धिहराय नमः ओम सौम्याय नमः धीनात्मगुणवर्धिन्ये नमः पुत्रपौत्रफलाय नमः ओम स्निग्धाय नमः ओम भृतादिकवर्धिन्ये नमः ओम पुनापत्यसमादिन्ये नमः पूज्याघोषदात्रे नमः ओम नानाविज्ञानवर्धिन्ये नमः बुद्धिशूद्रि तदात्ये नमः ओम महादेव्ये नमः ओम सर्वसम्प्राच्यदात्रे नमः विद्यामङ्गलान्ये नमः ओम भवसंसारदायिन्ये नमः ओम योगे नमः सर्वदेवेशङ्कर्ये नमः सर्वस्मिन्ये नमः विजयलक्ष्मी नमः ओम सर्वलक्ष्मी नमः लक्ष्मी स्वरूपाय नमः ओम सर्वसम्पाददुरिताय नमः ओम लक्ष्मी समाहाराय नमः ओम पद्मालयाय नमः ओम पद्मनाभहृदयाय नमः ओम पद्मनाभजन्ये नमः ओम हृदयजन्मविनाशिन्ये नमः परधनानि समर्पयामि धनलक्ष्मी देवतानुग्रहकरा सिद्धत्वेन महालक्ष्मी अनुग्रहकरा सिद्धत्वेन पुष्पादीन् पूजयामि पुष्पमालान् समर्पयामि धूपमाग्रहयामि धूपमाग्रहयामि ओम दशांगं तद्रोपेदं तदन्तं सुगन्धं सुगन्धपरिमलद्रव्याणि धूपोऽयं प्रतिगृह्यताम् धूपमाग्रहयामि दीपं दर्शयामि नैवेद्यम् जय कनक दुर्गा माता की जय महालक्ष्मी माता की जय స్వాగతించాలి కాబట్టి హారతి అవుతుంది హారతి అవుతుంటే చప్పట్లు కొట్టాలి ఓం హిరణ్యపాత్రం హరోం ఓం మందరాదో మరవ్యోసానీతి ఏకదా బ్రహ్మణముపహారతి ఏకదైవం యజమాన ఆయుస్తేజో దదాతు సామ్రాజ్యం భోజ్యం సదాజ్యం వైరాజ్యం పారమేశికం రాజ్యం మహారాజ్యాధిపత్యం సర్వమంగళం శుభమంగళం శ్రీ మహాలక్ష్మే చ ఆనందమంగళకర్పూర నీరాజనం నిత్యశ్రీరస్తు నిత్యమంగళాని భవంతు సంతత శ్రీరస్తు మహాలక్ష్మే చ ఆనందమస్తు మంగళం శ్రీ మహాలక్ష్మీ శారదాయే సుమంగళం महिषासुरमर्दिनी महागौर्ये च मङ्गलम् कनकं महालक्ष्मी सुवर्णाच मङ्गलम् श्रीमङ्गलं शुभमङ्गलम् तां सत्ये च आनन्दमङ्गलकर्पूरनीराजनम् कर्पूरनीराजनशुद्ध आचमनीयं समर्पयामि कर्पूरनीराजनानि दर्शयामि कर्पूरनीराजनशुद्ध आचमनीयातेनां मङ्गलकर्पूरनीराजनानि बोलो दुर्गा माता की जय महालक्ष्मी माता की जय धनलक्ष्मी माता की जय कनकलक्ष्मी माता की जय श्री महाकनकलक्ष्मी देवतानां आनंदमंगल कर्पूर नीराजनानि समर्पयामि कर्पूर नीराजनानि दर्शयामि कर्पूर नीराजनानि संदर्शयामि कर्पूर नीराजनानि दृश्ययामि మీరెవ్వరూ ఎక్కడి నుంచి లేవద్దమ్మా మీ దగ్గరికి హారతి వస్తుంది ఎక్కడ వాళ్ళు అక్కడే కూర్చొని హారతి తీసుకొని నమస్కారం చేసుకోవాలి
చూసి बोलो महालक्ष्मी माता की कामाय मख्यम कामे सरोवै सरोवरादो कुबेराय श्रवणाय महाराजाय नमः ओम सा वाचा क्रमणां वेदोक्त सुवर्ण दिव्य मंत्र पुष्पाणि समर्पयामि आत्मदर्शनां रक्षरक्षपाणेश्वरीं रक्षरक्ष श्री महालक्ष्मी देवतानां वेदोक्त सुवर्ण दिव्य मंत्र पुष्प आत्मदर्शन अर्चितानां समर्पयामि मनस्संकल्पयुक्तानां आत्मदर्शन अर्चितानां विवाहरोहिणी सर्वोपचार वेदोपचार भक्तोपचार मंत्रोपचार सिद्धोपचार इदाचिति पूजानां समर्पयामि सर्वोपचारिकानां समर्पयामि मायादेवी परिपूर्णं सदस्तुमे अनया ध्यान आवाहनादि षोडशोपचार पूजानां सुप्रीत सुप्रसन्ना व्रतो भवतु सुप्रीतातु सर्वोपचारिकानां समर्पयामि शास्त्रांग नमस्काराणां समर्पयामि मनसा आचाक्रमणान् वेदोक्त सुवर्ण दिव्य मंत्र पुष्प आत्मदर्शन अर्चितानां शास्त्रांग नमस्काराणां दीर्घमायुः దృష్టి నా పైన పెట్టండి నేను చెప్పే మంత్రం పైన మాత్రమే పెట్టండి నేను చెప్పే విధానాన్ని మాత్రమే పాటించండి తమలపాకులో వక్క ఉంటుంది ఆ వక్కను గౌరమ్మలా మార్చుకోండి ఆర్కెస్ట్రా కొద్దిగా పని చేసుకోవాలండి ఒక 10 నిమిషాలు మాత్రమే కొంచెం సౌండ్ తగ్గించుకోండి దాంపత్యంలో